श्री गणेश कवचम् श्री गणेशाय नमः। गौर्योवाच एषोचितफलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः। अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुम्। तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडस् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसंघे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः। कौबेर्यां निधिपः पाया देशान्यामीशनन्दनः। दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतद् दिनानामेकविंशति। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः
कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचिद् राक्षसासुरवेताल दैत्यदानवसम्भवा। श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गङ्गणपतये नमः। गौर्योवाच एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः कौबेर्यां निधिपहपाया देशान्यामीशनन्दनः दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च
गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् कच्चित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गङ्गणपतये नमः। गौर्योवाच एषोचितफलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं
धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः कौबेर्यां निधिपहपाया देशान्यामीशनन्दनः दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतां मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् कच्चित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गङ्गणपतये नमः। गौर्योवाच एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः गणेशस्तु मुखं कण्ठं
पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिंगम गुह्यम सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुसंघे ऊरु मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामीशनन्दनः दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भोर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गङ्गणपतये नमः। गौर्योवाच एषोचितफलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तमा दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे
त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदाम् द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुं तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बोजठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिंगम गुह्यम सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुसंघे ऊरु मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः कौबेर्यां निधिपः पाया देशान्यामीशनन्दनः दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् कच्चित्
राक्षसासुरवेताल दैत्यदानवसम्भवा। श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गङ्गणपतये नमः। गौर्योवाच एषोचितफलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म करतेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः। अतोऽस्य कण्ठे किञ्चित् त्वां रक्ष्यार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः। कौबेर्यां निधिपहपाया देशान्यामीशनन्दनः। दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान्दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतद्
दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानव संभवा। श्री गणेश पुराणे उत्तरखंडे बालक्रीडायां षडशीतितमेऽध्याये गणेश कवचं श्री गणपतिदेवार्पणमस्तु। ओम गं गणपतये नमः। गौर्योवाच एषोचितफलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म करतेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुं। तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थिदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बोजठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिंगं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसंघे ऊरु मंगलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वांगानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठितोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वयव्यां गजकर्णकः। कौबेर्यां निधिपः पाया देशान्यामीशनन्दनः। दिवाव्यावेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः।
ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान्विकटोऽवतु भोर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतद् दिनानामेकविंशति तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदत्रिवारितः सराजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् कच्चिद् राक्षसासुरवेताल दैत्यदानवसम्भवा श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां षडशीतितमेऽध्याये गणेशकवचं श्रीगणपतिदेवार्पणमस्तु। ॐ गं गणपतये नमः।